Myself Vaishnavi Maske. The shloka allotted for me from the chapter 4th Roganutpadaniya Adhyaya. The shloka numbers are from 1 to 5. The first shloka is Vegan न धारयेत द्वात विन्मुत्र क्षवत्रुट क्षुधाम निद्राकास श्रमश्वास झुंबा अश्रु छर्दी रेतसाम. Second shloka अधोवातस्य रोधेन गुल्म उदावर्त रुक्लमः वातमूत्र शकृत्संग दृष्ट्य अग्निवद हृद्गदाः. Third shloka is शकृतः पिण्डिको द्वेष्ट प्रतिश्याय शिरोरुजः ऊर्ध्ववायुः परिकर्तो हृदयस्योपरोधनम्. Fourth shloka is मुखेन विट्प्रवृत्तिश्च पूर्वोक्ताश्च मयः स्मृताः अङ्गभङ्गाश्मरिबस्तिमेढ्र वंशनवेदनाः. Fifth shloka is मूत्रस्य रोधात् पूर्वे च प्रायो रोगाः तदौषधं वर्तव्यङ्गावगाहश्च स्वेदनं बस्तिकर्मच्च.